कस्मिंश्चित् वने खरनखरः नाम सिंहः प्रतिवसति स्म। एकदा सः क्षुधया पीडितः सन् वने इतस्ततः परिभ्रमति स्म। सिंहः: हे भगवन्, कीदृशं वनमिदम्, अत्र एकोऽपि मूषकः न लभ्यते। यः शशकः दृष्टः सोऽपि व्यायामशालां गत्वा तादृशः पुष्टः जातः यत् हस्ते न आयातः। यदि अद्य किञ्चिद् न लभ्यते तर्हि मया तृणं खादितव्यम्। यद्यपि सिंहः कदापि तृणं न खादति, सत्यपि तस्य शाकाहारी भवितुम् इच्छा स्यात्। क्षुधार्तो न तृणं चरति सिंहः, किन्तु गजं हन्ति। विपन्नो अपि कुलीनो न त्यजति निजं धर्मम्। अर्थात भूख से व्याकुल होने पर भी शेर घास नहीं चरता, वह हाथी का ही शिकार करता है। कुलीन व्यक्ति संकट में होने पर भी अपने स्वभाव और धर्म को नहीं छोड़ता। सिंहः: श्लोकः तु समीचीनः अस्ति, परन्तु गजः कुत्र अस्ति? अत्र एकोऽपि मूषकः न लभ्यते। यः शशकः दृष्टः सोऽपि व्यायामशालां गत्वा तादृशः पुष्टः जातः यत् हस्ते न आयातः। यदि अद्य किञ्चिद् न लभ्यते तर्हि मया नृपप्रतिष्ठां त्यक्त्वा मुद्गफली खादितव्या भविष्यति। स्वभावं तु न त्यजामि, परं क्षुधाकारणात् मम गर्जनम् अधुना म्याऊम् इति ध्वनिं कर्तुं प्रवृत्तम्। कोऽपि जीवः लभेत्। सिंहः गुहां दृष्ट्वा: अहो, इदं किमस्ति? एका गुहा। सुगन्धः तु तादृशः आगच्छति यथा अन्तः किञ्चित् नूतनं पनीरटिक्का भोजनं। ममाशयः नूतनः आहारः निवसति। चलतु, अन्तः गत्वा दीर्घनिद्रा अवस्थायां गच्छामि। यदा स्वामी आगमिष्यति तस्मै आश्चर्य उपहारं दास्यामि। सिंहः निभृतं पादाभ्याम् अन्तः प्रविशति। अन्तः गत्वा सः एकस्मिन् कोणे निलीयते एवं आत्मना सह वार्तालापं करोति। वत्स खरनखर, केवलं क्षणमात्रस्य वार्ता अस्ति। निजं मुखं पिहितं कुरु, अन्यथा तव श्वासदुर्गन्धेन शिकारः बहिरेव पलायिष्यते। श्रीगालः दधिपुच्छः उपनेत्रं धृत्वा आगच्छति। सः किञ्चित् गायति: निजं गृहं निजा गुहा सर्वोत्तमा। अद्य तु दिनपर्यन्तं बहु परिश्रमः कृतः। अधुना गत्वा चलचित्रजालकं द्रक्ष्यामि, तथा च शयिष्ये। श्रीगालः सहसा तिष्ठति। तिष्ठ तिष्ठ, इदं किमस्ति? भूमौ एते विशालाः पदचिह्नानि। एषः तु सिंहस्य पदः, तदपि महाराजाकारस्य। एते अन्तः तु गताः, परं बहिरागमनस्य चिह्नानि कुत्र सन्ति? अन्तः कोऽपि अवाञ्छित अतिथिः तु न उपविष्टः। श्रीगालः भयेन कम्पते, ततः स्वमस्तिष्के हस्तं स्थापयति। वत्स दधिपुच्छ, यदि त्वम् अन्तः गमिष्यसि तर्हि श्वः समाचारपत्रे तव चित्रं मुद्रितं भविष्यति। बुद्ध्या विचारय। सिंहः तु राजा अस्ति, परं श्रुतं यत् बुद्धौ किञ्चित् दुर्बलः वर्तते। चलतु, एकां मिथ्या आह्वानं कुर्मः। यस्य नास्ति स्वयं प्रज्ञा, शास्त्रं तस्य करोति किम्? लोचनाभ्यां विहीनस्य दर्पणं किं करिष्यति? अर्थात जिस व्यक्ति के पास स्वयं की बुद्धि नहीं होती, शास्त्र उसका क्या भला कर सकते हैं। ठीक वैसे ही जैसे आँखों से हीन व्यक्ति के लिए दर्पण बेकार है। श्रीगालः गुहायाः मुखे हस्तं धृत्वा उच्चैः वदति: भो भो, हे मम प्रिये गुहे, हे मम चतुर गृहयन्त्र, किं त्वं सुप्तासि उत तव सम्पर्कजालकं नष्टमभवत्? सिंहः मन्दस्वरेण: एषः उन्मत्तः श्रीगालः गुहाया सह वार्तालापं किमर्थं करोति? किम् एषा गुहा एलेक्सा माध्यमेन प्रचलति? श्रीगालः: पश्य गुहे, आवयोः सन्धिः स्मरते खलु? यदा अहम् आगच्छामि त्वं वदसि: नमस्ते स्वामिन्, कथमसि? अद्य त्वं तूष्णीं किमर्थमसि? यदि त्वं प्रत्युत्तरं न दास्यसि तर्हि अहम् अधुना एव मम सदस्यता निरस्तीकरिष्यामि, तथा पार्श्वस्थव्याघ्रस्य गुहायां स्थानान्तरितः भविष्यामि। सिंहः अन्तः स्वेदयुक्तः भवति। अहो बत, एषा तु अति आधुनिकगुहा वर्तते। यदि अहं न वदिष्यामि तर्हि एषः आहारः हस्तात् गमिष्यति। मया स्वरः परिवर्तनीयः, किञ्चित् कोमलं भवितव्यम्। भयसन्त्रस्तमनसां हस्तपादादिकाः क्रियाः प्रवर्तन्ते न वाणी च वेपथुश्च अधिको भवेत्।
अर्थात डरे हुए मन वाले लोगों के हाथ पैर काम करना बंद कर देते हैं, उनकी वाणी साथ नहीं देती और शरीर में कंपन बढ़ जाता है। सिंहः एषा गुहा नूनं मत भीता अस्ति, अहमेव उत्तरं ददामि। सिंहः कंठं शोधयन् अहं तनुस्वरेण नमस्ते दधिपुच्छ महोदय, स्वागतं भवताम्, अन्तः आगच्छतु। ममाशयः गुहाया भवते कम्बलं प्रसारितमस्ति। सम्पूर्णा गुहा सिंहस्य उच्चगर्जनेन प्रकम्पते, पक्षिणः उड्डीयन्ते। श्रीगालः हसन् महाराज, भवतां कोमलध्वनिं श्रुत्वा मम कर्णौ धन्यौ अभवताम्। ब्रह्मदेवेन सृष्टिः रचिता, परन्तु वदन्ति पाषाणगुहा रचयितुं कदाचित् विस्मृतवान्। भवान् सुखेन मम गुहायां रात्रौ भोजनस्य प्रतीक्षां करोतु, अहं चलितः अन्यां गुहामन्वेष्टुम्। अनागतं यः कुरुते स शोभते, स शोचते यो न करोति अनागतं। वने अत्र संस्थस्य समागता जरा, बिलस्य वाणी न कदापि मे श्रुता। अर्थात जो आने वाली मुसीबत का पहले ही अंदाजा लगा ले वही सुखी रहता है, और जो उपाय नहीं करता वह दुखी होता है। इस जंगल में रहते हुए मैं बूढ़ा हो गया, पर मैंने कभी गुफा को बोलते नहीं सुना। तर्हि मित्राणि, अस्याह कथायाः का शिक्षा लब्धा? जो आने वाली मुसीबत का पहले ही अंदाजा लगा ले वही सुखी रहता है। यदि तव गृहं तव सह वार्तालापं कर्तुम् आरभ्यते तर्हि अवगच्छतु यत् वा तु तव गृहे प्रेतः अस्ति, अथवा कोऽपि सिंहः तव भोजः भक्षयितुं प्रतीक्षारतः अस्ति। कृपया हमारे चैनल @mmv34666 को सब्सक्राइब कर दें।